साम्प्रतं छात्रा समागतानं अतिथीनां कृते स्वागतगीतं ज्ञास्यन्ति। अभिनन्दनं हि देवतः शुभवन्दनं प्रियते
का रोगस्य ज्ञानम अभवत् किम्? न जाने रोगस्य ज्ञानमेव न भवति तथापि औषधं दत्तवती सम्यक् औषधं स्वीकुरु नो चेत् अन्यत् प्रदर्शयतु अहं गच्छामि। मम पुत्र कोपि चादुटनादिकं कृतवान् अस्ति अहं तांत्रिकं दर्शयामि। हरि ओम् प्रेतानं महोदय अस्ति भवान् कृपया मम गृहम् आगच्छतु मम पुत्रस्य स्वास्थ्यं सम्यक् नास्ति न जाने किं वदति कृपया शीघ्रम् आगच्छतु। हरि ओम् सावधान बालका नाम दृष्ट्वा दुरातेव भूता प्रेता पिशाचा पलायनं कुर्वन्ति। अहं संस्कृत शिक्षिका वदामि। कृपया शीघ्रम् आगच्छतु मम भ्रातु दशां पश्यतु। किम् अभवत् कथं पगला संजाता अस्ति? तर्हि अहम् आगच्छामि शीघ्रम् आगच्छतु। आम् हरि ओम् हरि ओम् यत्त्वं पगला संजाता उत्तमम् एतादृशः एव ज्वरः संस्कृतज्वरः यदा भवति तदा अस्माकं कल्याणं भविष्यति। यदि वयमपि संस्कृतज्वरेण ग्रस्ता भवामः तदा संस्कृतस्य उत्थानं भविष्यति। यदा संस्कृतस्य उत्थानं भविष्यति तदा एव देशस्य उत्थानं भविष्यति। जयतु संस्कृतं वदतु संस्कृतं। धन्यवादः। श्रीपरमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवान् उवाच पूर्वमूलमलशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अगश्च पूर्वं प्रतिभासस्य शाखा गुणप्रवृत्ता कर्मानुबन्धीनि मनुष्यलोके न रूपमस्ते न ततोपलभ्यते नान्दो न जातिर्न च संप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं मसङ्गशस्त्रेण दृढेन चित्त्वा ततापदं तत् परिमार्गितव्यं यस्मिन् गतानानि वर्तन्ति।
भूय तमेव चार्यं पुरुषं प्रपद्ये यदा प्रवृत्ति प्रसिद्धा पुराणी निर्माणमोहादिकसङ्गदोष अध्यात्मनित्या विनिवृत्तकामा वन्वै विमुक्ता सुखदुःखसंज्ञै कर्षन्त मूढापदमं भयं नादत भासयते सूर्यो नाशशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातन मनः शस्मानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युक्तामतीश्वर क्रिमिपरितानि संयाति वायुर्गन्धानि वाशयान् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्राणमेव च अदेशाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यवितात्मानो नयनं पश्यन्त चेतसा यदा दृतिवतं तेजो जगद्भासयते किलं यच्चन्द्रमसि यच्चात्मा तत्तेजो विद्धिमामकं गामाविश्वभूतानि धारयाम्यहमोजसा उष्णामि चोषधि सर्व सोमो भूत्वा रसात्मकम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं निधिसन्निविष्टो मतः स्मृतिज्ञानमवोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतेदविदेव चाहं वापिनो पुरुषो लोके चरस्साक्षर एव च चरस्सर्वाणि भूतानि कूटस्थोच्चर उच्यते उत्तमः पुरुषस्मन्य परमात्मे उदारित यो लोकत्रयमाविश्य विवर्तव्यय ईश्वर यस्माच्छरमनीतोऽहम् अक्षरादपि चोत्तमः अतो श्रीयोगे वेदे च प्रथिता पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमः स सर्वविद्वदिमः सर्वभावेन वारदा इति कीयतमं सहस्रम् इति मुक्तं मया यदा एतत् बुद्ध्वा बुद्धिमानः स्यात् इति कृष्णश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। अनन्तरम् एकस्य गीतस्य ज्ञानं भविष्यति। प्रभातं नवं लसति सखी वृन्दावनम् भाति प्रभातं नवं लसति सखी वृन्दावनम् अग्नि नवीना गगनं नवीनम् अग्नि नवीना गगनं नवीनम् रूपं रूपं वेराजो नवं लसति सखी वृन्दावनम् राजो नवं लसति सखि वृन्दावनम् पत्रं नवीनं पुष्पं नवीनं पत्रं नवीनं
मध्ये राष्ट्रीय संस्कृत संस्थानस्य प्रोफेसर भारत भूषण महोदयाः विराजन्ते तेषां अस्माकं संस्कृत अध्यापकानां उपरि बहु कृपा भवति समये समये ते अत्र आगत्य अस्माकं मार्गदर्शनं कुर्वन्ति अतः अहं प्रार्थये यत् ते अत्र आगत्य अस्माकं छात्राणां कृते अध्यापकानां कृते आशीर्वाद स्वरूपेण किमपि वदन्तु भारतभूषण गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः नमः सभाभ्य परम श्रद्धेया जयपुर जयपुरिया विद्यालयस्य प्राचार्य महोदया अस्माकं संस्कृत विभागस्य श्रद्धेयाः डॉक्टर सुधीर महोदयाः विनोद कुमार महोदयाः रत्नसेन जी वंदना अस्माकं अन्ये आचार्याः येषां नामे न ज्ञायते सर्वे श्रद्धेयाः आचार्याः विदुषुष्यश्च अस्माकं प्रियांसः छात्राः प्रियस्य छात्राश्च अत्र यत् वातावरणं जातं संस्कृतमयं वातावरणं अमृतमयं वातावरणं तत्र छात्राणां यः कार्यक्रमः वस्तुतः तं कार्यक्रमं दृष्ट्वा इदानीं मनसि भवति तत्रैव मनः इदानीं तत्रैव वारं वारं तस्यैव स्मरणं भवति कीदृशं छात्राणां
कीदृशः उत्साहः कथम अभिव्यक्तिः अतीव शुद्धम् उच्चारणं छात्राणाम् आसीत्। छात्राणां कार्यक्रमं दृष्ट्वा मया अनुमीयते यतोपि अहमपि अध्यापकः। वस्तुतः अत्रत्याः ये अस्माकं संस्कृताध्यापकाः सन्ति बहु परिश्रमेण ते पाठितवन्तः। कार्यक्रमं दृष्ट्वा बालकानाम् उच्चारणम् अभिव्यक्तिः यथा मया तु चिन्तितं। वस्तुतः एते गृहेपि संस्कृतमेव वदन्ति। स्वाभाविकी संस्कृति आसीत्, सहजा सरला भाषा। यथा अस्माभिः हिन्दीभाषां वदामि तत्र हिन्दीभाषणे अहं चिन्तयामि किं कः नियमः किं व्याकरणम् अभिचिन्त्य मया उच्यते। भाषा कृते तु अभ्यासः अपेक्षितः वर्तते। आदौ अभ्यासः पश्चात् व्याकरणं भवति। दर्शभूताः कार्यक्रमाः सर्वस्मिन् राष्ट्रे स्यात्। यतोहि यदा छात्राः ये आधुनिकाः छात्राः सन्ति ये आङ्ग्लभाषां पठन्ति ते यदा एतादृशं कार्यक्रमं पश्यन्ति तदा प्रेरणा प्राप्स्यन्ति। भो एतादृशाः छात्राः इङ्ग्लिश् भाषां पठन्नपि एते संस्कृतं कीदृशं स्वाभाविकं वदन्ति, तत्र श्रवणे मनने चिन्तने एतेषां कीदृशः संस्कारः वर्तते। वस्तुतः संस्कृतशब्दस्य अर्थः एव वर्तते संस्कारयुक्तः। संस्कारयुक्तः या भाषा सा भाषा संस्कृतभाषा। तर्हि संस्कृतभाषामाध्यमेन यद् अस्माभिः किञ्चित् पठ्यते तर्हि वस्तुतः अस्माकं जीवनेपि संस्कारः समागच्छति। अस्माकं चिन्तनम्, अस्माकं व्यवहारः, अस्माकम् आचारविचारः सर्वे संस्कृताः भवेयुः। अतः अस्माभिः संस्कृतं पठितव्यं। पुनः वारमेकम् अत्र उपस्थिताया अस्माकं श्रद्धया प्राचार्याः तान् नमामि। सर्वेभ्यः आचार्येभ्यः नमः। सर्वान् छात्रान् सर्वाः छात्राः सर्वेषाम् अभ्युन्नतिः स्यात् इति ईश्वरं प्रार्थये इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्। अन्ते अहं विद्यालयस्य प्राचार्यं प्रोमी महोदयां प्रार्थये यत् ताम् उद्बोधयन्तु। भारतभूषण जी, आपका यहाँ आने के लिए बहुत बहुत धन्यवाद। That is because it had music, and you know music has no language. It has rhythm, so you enjoy it. But it is not that you could not understand the other things. That is because you've been listening to Sanskrit right from childhood. You may not have been able to speak the way we should speak. Nonetheless, you can understand it because it is a part of your curriculum. And it's very essential. The way Professor Saab said just now, that what does Sanskrit mean? How many of you could understand? Anybody could tell me what does Sanskrit mean? Anyone who would like to come here? Sanskrit means sanskar. Like if we read Sanskrit, then our life is also becomes like Sanskrit, and we will get too much sanskar from Sanskrit. That is why we read Sanskrit, and Sanskrit's main opportunity is to give sanskar to ourselves. Very good. What is the first thing that we do? Yes, we light the lamp. And we should not associate Sanskrit with any religion. There are Muslims who speak good Sanskrit, and your own school is an example of that. How many, you saw the third girl who was standing here reciting the 15th chapter of the Gita. And she happens to be in her house, Sanskrit is not spoken, but she has picked it up from here because Sanskrit is not associated with any religion. Every
religion has a sanskar. It teaches you sanskar. And Sanskrit is essential because from here you understand the sanskars which are there incorporated in your scriptures. Do you know why we celebrate, why we are here to celebrate which day? Sanskrit Day. And when is Sanskrit Day celebrated? Every year it is on Raksha Bandhan Day. And what is the reason? This morning I came to know the reason and I really liked it. That is why I want to share it with you. Anyone who knows the reason? Well, who wrote Mahabharat? Who wrote Mahabharat? Ganesh ji. And who dictated it to Ganesh ji? He was the composer, he dictated it, and eventually, true, it was written by Lord Ganesh. And then there is a very important component of Mahabharat. What is the most important thing in Mahabharat, most important component of Mahabharat? That's a separate book of 18 chapters. Gita. So on this day, Vedvyasji had started telling the Gita. And that is why Sanskrit Day is given so much importance. That on this day, the Gita, he had started saying that and Ganeshji had started writing it. So, you know which Adhyaya was recited here, Gita? 15th chapter. And you all know so many shlokas of the 15th chapter. Children, right from lighting the lamp to the end of the program, everything in our philosophy, in the Indian culture, is based on sanskars. And we say that Sanskrit language brings these sanskars to us. You know, if you read the Vedas and if you read these scriptures, every sanskar that is incorporated, folding hands, lighting the lamp, the reason for it, everything is given there. Now, the benefit of reading, you say that, ma'am, if we read Sanskrit, it's okay, but in English also all this is given. Then why read Sanskrit? When you read Gita, then the Gita, which language do you read in mommy and papa? Sanskrit or Hindi? Hindi. The Hindi ki Gita, wo Vedvyasji ne nahi batai, na hi wo Ganesh ji ne likhi hai. Wo Gita wo hai, जो संस्कृत के श्लोकों से लोगों ने अपने आप इंटरप्रेट करके लिखी है और आपके मम्मी पापा वो ही पढ़ रहे हैं और हम लोग भी सब वही पढ़ते हैं क्योंकि हमें संस्कृत नहीं आती लेकिन जो एक्चुअल गीता बताई गई दैट इज रिटन इन संस्कृत और जितनी बार आप बड़े होकर गीता पढ़ेंगे उतनी बार आपको उसमें कुछ नया मिलेगा लेकिन आप उसको पढ़ तब सकते हैं जब आपको संस्कृत आए नहीं तो आप वो गीता पढ़ रहे हैं जो किसी दूसरे की बताई हुई है वे वैसी की बताई हुई नहीं है जैसे आप लोग अगर कोई स्टोरी मैम सुनाती है क्लास में व्हेन यू डू अ लेसन व्हाट डू यू एंजॉय मोर राइटिंग द आंसर ऑन योर ओन और व्हेन द टीचर डिक्टेट्स व्हेन डू यू लर्न मोर व्हेन यू राइट ऑन योर ओन यू लर्न मोर यू लर्न बेटर बट इफ द टीचर गिव्स यू द आंसर then it is just mugging it up. वो फिर आपका हिस्सा नहीं है इसलिए संस्कृत जानना जरूरी है क्योंकि जितने श्लोक संस्कृत में हैं जब आप उनको पढ़ेंगे तो आप उनका मतलब धीरे धीरे अपने आप समझेंगे और अपनी इंटरप्रिटेशन होगी अपने हिसाब से समझेंगे तो वो आपकी जिंदगी का हिस्सा बनेगा लेकिन किसी दूसरे के बताए हुए शब्द जल्दी से आपका हिस्सा नहीं बन सकते Learning is best when it comes on its own. It is a part of you only when you learn it yourself and you are willing to learn. So on this day, I will just make one request that this knowledge is being given to you, but to take it or not is your what? Choice. And if you take it now, then in the later years, you will really thank the school for giving this to you because when you are free and you want to read something, every answer is given in the Gita for everything.
सच बोलना चाहिए, क्यों बोलना चाहिए, और अगर कभी झूठ बोलना पड़े तो फिर किस सर्कमस्टेंसेस में बोलना चाहिए, उसका जवाब भी गीता में मिलता है। और किसी से लड़ाई करनी है तो किन सर्कमस्टेंसेस में करनी है, उसका जवाब भी गीता में है। दैट इज व्हाई यू नीड टू नो एवरी श्लोक ऑफ द गीता, बट फॉर दैट यू हैव टू नो संस्कृत। सो कैन वी टुडे प्लेज that we will take interest, more interest in our Sanskrit classes. This is not an opportunity which is given in every school and you are getting it here. So please understand, it's a big thing. You should thank God for it. And thank you so much for being there. Thanks to the entire Sanskrit department for organizing it and to all the teachers who are here managing the children. Thank you so much, everyone. श्री विनोद तिवारी महोदय आहयामि। नमः सभाभ्य सभाभ्यश्च नमो नमः। वागर्थाय संप्रीतौ वागर्थ प्रतिभक्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। परम आदरणीयाः यत् पूर्वं बालकाः कथयन्ति ये आगता समुपस्थिता ते देवतुल्यजनाः, ते देवतुल्याः ऋषिकल्पाः, आदरणीयाः प्रातस्मरणीयाः गुरुकल्पाः प्रोफेसर भारतभूषण त्रिपाठी महाभागाः कृत्वा दास्यन्ति ताम् अहम् हृदयतः विद्यालयपक्षतः स्वपक्षतः संस्कृतपक्षतः धन्यवादं विहरामि। ततः परम् अस्य अस्माकं विद्यालयस्य कार्यदक्षाः निपुणाः वाक्पटुताः यत् प्रोम्नी महाभागाः ये वस्तुतः शरीरे संस्कारे जीवने संस्कृतं निवसन्ति ताम् अहं स्वपक्षतः विभागपक्षतः भूरि भूरि धन्यवादं विहरामि। ततः परम् अस्य विद्यालयस्य उपाचार्यमहोदयः आरणीयाः विद्यार्थी महाभागाः ताम् अहं स्वं धन्यवादं विहरामि। ततः पदं के कथयन्ति अहम् अस्य कार्यक्रमस्य ये किञ्चित् अपि सहयोगं करोति ते सर्वे जनाः यत् संस्कृतस्य कार्यमस्ति, संस्कारस्ति सर्वे कथयन्ति, संस्कृतभारतस्य प्राण अस्ति ये सर्वे कथयन्ति, तां संस्कृतं कृते यदि ये एकक्षणमपि दास्यन्ति तेषां सर्वेषां कृते धन्यवादं विहरामि, धन्यवादं विहरामि, धन्यवादं विहरामि च। नमः। इदानीं वन्दे मातरं भविष्यति।